ॐ। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ गुं गुरुभ्यो नमः। इन्द्र उवाच। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मि नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवि महालक्ष्मि नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी। सर्वदुःखहरे देवि महालक्ष्मि नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी। मन्त्रमूर्ते सदा देवि महालक्ष्मि नमोऽस्तु ते। आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी। योगज्ञे योगसम्भूते महालक्ष्मि नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे। महापापहरे देवि महालक्ष्मि नमोऽस्तु ते। पद्मासनस्थिते देवि परब्रह्मस्वरूपिणी। परमेशि जगन्मातः महालक्ष्मि नमोऽस्तु ते। श्वेताम्बरधरे देवि नानालङ्कारभूषिते। जगत्स्थिते जगन्मातः महालक्ष्मि नमोऽस्तु ते। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मि नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवि महालक्ष्मि नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी। सर्वदुःखहरे देवि महालक्ष्मि नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी। मन्त्रमूर्ते सदा देवि महालक्ष्मि नमोऽस्तु ते। आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी। योगज्ञे योगसम्भूते महालक्ष्मि नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे। महापापहरे देवि महालक्ष्मि नमोऽस्तु ते। पद्मासनस्थिते देवि परब्रह्मस्वरूपिणी। परमेशि जगन्मातः महालक्ष्मि नमोऽस्तु ते। श्वेताम्बरधरे देवि नानालङ्कारभूषिते। जगत्स्थिते जगन्मातः महालक्ष्मि नमोऽस्तु ते। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मि नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवि महालक्ष्मि नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी। सर्वदुःखहरे देवि महालक्ष्मि नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी। मन्त्रमूर्ते सदा देवि महालक्ष्मि नमोऽस्तु ते। आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी। योगज्ञे योगसम्भूते महालक्ष्मि नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे। महापापहरे देवि महालक्ष्मि नमोऽस्तु ते। पद्मासनस्थिते देवि परब्रह्मस्वरूपिणी। परमेशि जगन्मातः महालक्ष्मि नमोऽस्तु ते। श्वेताम्बरधरे देवि नानालङ्कारभूषिते। जगत्स्थिते जगन्मातः महालक्ष्मि नमोऽस्तु ते। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते। शङ्खचक्रगदाहस्ते महालक्ष्मि नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी। सर्वपापहरे देवि महालक्ष्मि नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी। सर्वदुःखहरे देवि महालक्ष्मि नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी। मन्त्रमूर्ते सदा देवि महालक्ष्मि नमोऽस्तु ते। आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी। योगज्ञे योगसम्भूते महालक्ष्मि नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे। महापापहरे देवि महालक्ष्मि नमोऽस्तु ते। पद्मासनस्थिते देवि परब्रह्मस्वरूपिणी। परमेशि जगन्मातः महालक्ष्मि नमोऽस्तु ते। श्वेताम्बरधरे देवि नानालङ्कारभूषिते। जगत्स्थिते जगन्मातः महालक्ष्मि नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान् नरः। सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं। द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः। त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं। महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।